नमः। हरि ओम। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। कुलदीपं महाविद्यां गुणसागरसुधाकरं सन्न्यासं पदं वन्दे योगसिद्ध्यात्मकं गुरुम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोधमुख्यो श्रीरामदूतं शिरसा नमामि। हरि ओं। हिरण्यवर्णां हरिणीं सवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमावः जातवेदो लक्ष्मीर्मणपगामिनीं यस्यां हिरण्यं विन्ध्येयं कामस्त्वं पुरुषाणां नस्तपूर्वां प्रथमज्ञामस्ति नाथप्रबोधिनीं श्रियं देवीमवक्वये श्रीर्मार्धेवीतां कांसोऽस्मितां हिरण्यप्राकारमार्द्रां ज्वलन्तीं कृत्वां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तां यावक्वये श्रियं चन्द्रां प्रभासां रहसा ज्वलन्तीं श्रियं लोकेऽर्ध्यवचुष्टामुदारां वर्धिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण स्थितां त्वां आदित्यवर्णे तपसा धियातो वनस्पतिस्तव वृक्षोदबिल्वहादस्य फलानि तपसा नदन्तु मायान्ता रायाश्च वाक्या लक्ष्मीः उपैतुमां देवसखः कीर्तिं च वर्णासः राधद्भूतास्मि राष्ट्रेऽस्मिन् कीर्तिमुद्धिं ददातु मे क्षुत्पिपासामलाञ्जैष्टां लक्ष्मीर्नाशयाम्यहम् अभूदेमसमृद्धिं च सर्वानिर्वृतमेग्रहात् गन्धद्वारान्ध्रादर्श्यानित्यपश्चां करीषिणीम् ईश्वरेकं सर्वभूतानन्दां ह्यवक्मये स्त्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसत्काममागोदिं वाचस्यत्या मसीमहे वसो नागं रोमवन्यस्य मयस्त्री सृजतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रन्दसिग्धानि तिक्ली तव समे गृहे निषदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदाममावः आर्द्रां यक्करणीं यश्चीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदाममावः मावः जातवेदा लक्ष्मीर्मणपगामिनीं यस्यां हिरण्यं ध्येयं गावो दास्योऽस्मन् पुरुषानहं यस्य देहेता भूत्वा जुहयादाज्यवन्तहं श्रियः पञ्चदशश्च श्रीकामः शतपञ्चमेतो आनन्दकर्दमस्यैव चिक्लीता इति विद्याः रसेस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवताः पद्मासने पद्मपूरो पद्माक्षी पद्मसम्भवे त्वम्मामे येन सौख्यो लभाम्यहम् अश्वधायि च गोधायि धनदायि महाधने धनं मेतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्तस्व झाविगोरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभालक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्य धनं वसुः धनमिन्द्र बृहस्पति वर्णं धनमश्नुते वैनतेयस्वामं पिबतपुत्रः स्वामं धनस्य स्वामिनामख्यं ददातु स्वामिनेः नक्रमरं परमाश्चर्य नरभुवनाशुभामतिः भवन्ते कृतपुण्यानां भक्तानां श्रीसुवाक्यञ्जपेस्तदः वर्णं तदे विभावर्दिव अपरश्च विद्युतः स्वाहं सर्वबीजान्यपब्रह्म दिशो जहे पद्मप्रियपद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुपुरानुकूले पद्मालपद्मं महिसन्निधस्ता जासा पद्मासनस्तां विबलगडदले पद्मवत्रायताक्षी गम्भीरा पद्मना विस्तरपरिणता सुप्रवस्तार्तर्या लक्ष्मीर्दिव्यैर् गजेन्द्रैर्मणिगणगजरैर्नाविदाहेमकम्बैः नित्यहंसा पद्महस्ता मम वस्तुगृहे सर्वमाङ्गल्ययुक्ताः लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरे दासे समस्तदेववनितां लोकैकदीपां सुरां श्रीमन्मन्दकटाक्षा लाब्धाव्यपवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यसुरिन्धिरे सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वतीः श्रीलक्ष्मीर्लक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुरूपा समभेदमुद्रां
हरैर्वहन्तीं कमलासनस्तां बालार्कगालिपुरिवान्त्रेष्टमुदेहमुखा जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये द्वे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते भक्तोऽनुदावनन्तु यत्र धीरामनुभावाजमकृता अत्र सखाय सख्याया देवद्रेषा लक्ष्मी महितादिवाची प्रणो देवी सरस्वतीवाजे बिल्वाजनीवते धीरामवित्रेवतु इंद्राणी मांसनारीतोद्वस्नेमहमस्नमो नक्यस्य वनञ्जनधरसा मृदेवतेः छन्दस्वदेवता वेवसाने समानं योनिमन्तरञ्जि नूनयपत्ने संज्ञावचरतः प्रजापते केडुं कृन्वारे अजरे भूरिवेजसा हरिः ओं ज्योतिर्मयं शान्तमयं प्रदीप्तं विश्वात्मकं विश्ववरं निरीशमाद्यन्तशून्यं सकलं कलापः श्री विश्वकर्मण्यमहो नमामि हिमांस्तापमनादित्वा दृशिर्होतानि दशाधापितानः सा आशिषाद्रविणविस्तमानः नमस्तदावर आविवेश विश्वकर्मा मनसा यद्विहाय धाता विधाता वरमोदसन्दृतो देशाविष्टारि शमिषा मदन्ते यत्र पञ्चर्षेत् पर एकमाहो यो न पिता जनिता यो विधाता यो न सद अभ्यासज्जजानाः यो देवानां नामधा एक एव सगं सम्प्रश्नं भवनायं पन्याता आयजन्त भ्रमणकं समस्मार्थय पूर्वे जनितारो नमूनाः असोक्तारसोक्तारसाभिमाने ये भूतानि समक्रं वन्यमाने नतं विधाय इदं च जानान्यादुष्पाकमन्तरं भवाति निहारेण प्रावृता दिव्याजा दोत्रभवत्तध्यासत्तरन्ति परादेवा परायेना पृथिव्या परादेवीभिरसनैग्रहायत किग्गं सिद्ध्यर्पं रणं तद्राव यत्र देवाः गच्छन्त विश्वे समिध्यर्पं रणं तद्राव यत्र देवाः गच्छन्त विश्वे अजस्य नाभावर्ते कमर्पितं विस्मिन्निदं विश्वं भुवनपरिष्कृतो विश्वकर्मा ह्यजनिष्ठरेवाः आदित्यं सर्वम् अभवद्द्वितीयः तृतीयपिता जनिता औषधीनामपां गर्भा व्यवदात्ता विश्वदक्षुषा विश्वदो मुखो विश्वदो हस्ता उत विश्वदस्पाद सम्बाहुभ्यां नमद सम्पदत्रयभ्याम पृथिवीजनयं देवयेकः किग्गुघ्घणं कौसवृक्षासि यथाभ्यावा पृथिवीष्टदक्षः मनुष्यना मनसा उच्यते दध्यतिष्ठद्भुवनानि धारयन्नो हरिः ओम् शान्ति शान्ति शान्तिः अपरापुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्नानामञ्चन् पद्मसः फलोदकेन स्नापयामि सर्वमङ्गलमाङ्गल्ये जय रमारमण गोविंद गोविंद भद्राद्रि राम गोविंद गोविंद आंजनेय व्रत गोविंद गोविंद हरि ओम तत्सत् दैवी गायत्री वमवहारं